नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे विमान इंधन सञ्चयः द्विमासं यावत् अस्ति इति व्योमयानमन्त्री श्री राममोहन नायडू लोकसभायां प्रस्तावयति स्म। पश्चिमेष्या युद्धपश्चात्तले इन्धनलभ्यतायाः ऊनत्वे सति मूल्यमपि वर्धयति। अस्य पश्चात्तले एव विमानयात्रा शुल्कं वर्धापयितुं विमानयात्रा संघः निश्चिताय। अतीतदिने लोकसभायां व्योमयानमन्त्री श्री राममोहन नायडू एतत् विषयमधिकृत्य चर्चाम् अनयत्। विमान इन्धनविषये विविधराज्यानि विमानसङ्घेभ्यः विविधकराणि एव सम्पादयन्ति। यूपी राज्ये 1% करं विमानसङ्घः ददाति, किन्तु दिल्ली राज्ये इन्धनकरः 25% भवति। अतः एव व्योमयानमन्त्री विविधराज्यानां मुख्यमन्त्रिणां समारोहे करविषये समवायं कर्तुं निश्चिनोति इति ज्ञायते। स्वतन्त्रवाणिज्य अनुबन्धानां दुरुपयोगं नियन्त्रितुं सुवर्ण रजत प्लाटिनम् आभरणानां निर्यातविषये नियन्त्रणं कृत्वा केन्द्रसर्वकारः नूतननिर्णयः निर्दिशति। भारत आसियान् स्वतन्त्र वाणिज्य अनुसन्धानि आयातसङ्घः दुरुपयोगं करोति इति पश्चात्तले एव एषः कर्शनः निर्देशः प्राबल्यं करोति। तथापि पूर्णतया निर्यातलक्ष्यार्थम् आयातस्य प्रत्येकवित्तमेखला स्थापनानां च कृते आयातविषये नियन्त्रणं न बाधकं भविष्यति। बुधवारात् प्रभृति एषः निर्णयः तत्त्वतः आगच्छति इति केन्द्रसर्वकारः प्रस्तावयति स्म। धन्यवादः।